भवन्तः सर्वेपि पूर्वस्मिन् वीडियो मध्ये दृष्टवन्तः यत् समासोक्ति अलङ्कारः कः इति। तर्हि अद्य वयम् अप्पयदीक्षितविरचितः अलङ्कारग्रन्थः कुवलयानन्दानुसारेण प्रस्तुताङ्कुरः इति अर्थालङ्कारस्य विषये ज्ञास्यामः। तर्हि इदानीं वयम् एतस्य लक्षणम् एवं च उदाहरणस्य विषये ज्ञास्यामः। लक्षणं यथा प्रस्तुतेन प्रस्तुतस्य द्योतनं प्रस्तुताङ्कुरः किंभृङ्ग सत्यां मालत्यां केतक्या कण्टक्यद्धया। लक्षणस्य भावार्थः यथा यदा प्रस्तुतस्य अर्थात् उपमेयस्य वाक्यस्य कथनेन अन्यस्य प्रस्तुतस्य अर्थात् उपमेयस्य वाक्यस्य द्योतनम् अथवा अभिव्यक्तिः भवति तत्र प्रस्तुताङ्कुरः अलङ्कारः भवति। तर्हि भवन्तः सर्वेपि लक्षणं ज्ञातवन्तः। इदानीं वयम् एतस्य लक्ष्यस्य विषये ज्ञास्यामः। लक्ष्यं यथा किंभृङ्ग सत्यां मालत्यां केतक्या कण्टक्यद्धया। लक्ष्यस्य भावार्थः इत्थं भवति यथा काचित् नायिका एकनायकेन सह एकस्मिन् उपवने भ्रमन्ती आसीत्। तदा सा एकं भ्रमरं दृष्टवती। एवं च तं भ्रमरम् उद्दिश्य वदति यत् किं भ्रमरः भवतः पार्श्वे विद्यमानं मालतीपुष्पं त्यक्त्वा किमर्थं कण्टकेन परिपूर्णः केतक्या पार्श्वे गच्छति। एतद् भवति प्रस्तुतवाक्यार्थः। पुनः अस्यैव प्रस्तुतवाक्यस्य कथनेन अन्यस्य एकस्य अप्रस्तुतवाक्यस्य अभिव्यक्तिः जायते। तत् यथा सा नायिका तस्याः नायकं व्यङ्ग्यरूपेण कथयति यत् किं नायकः अहं भवतः पार्श्वे भवामि, पुनः अहमपि रूपवती अस्मि, तर्हि भवान् मां त्यक्त्वा किमर्थम् अन्यस्याः नायिकायाः पार्श्वे गच्छति इति पुनः प्रस्तुतार्थः। अतः अत्र भ्रमरस्य मालतीं त्यक्त्वा केतक्याः पार्श्वे गमनम् इति प्रस्तुतवाक्यम्। एवम् एतस्य एव वाक्यस्य व्यङ्ग्यरूपेण नायकस्य अन्यस्याः नायिकायाः पार्श्वे गमनम् इति पुनः प्रस्तुतार्थः। अतः अत्र प्रस्तुतस्य कथनेन पुनः प्रस्तुतस्य द्योतनं भवति। अतः अत्र प्रस्तुताङ्कुरः अलङ्कारः भवति। अहं चिन्तयामि यत् भवन्तः सर्वेपि प्रस्तुताङ्कुरम् अलङ्कारं ज्ञातवन्तः इति। यदि भवन्तः एतादृशानाम् अलङ्काराणां विषये ज्ञातुम् इच्छन्ति तर्हि मम यूट्यूब् चैनल् सब्स्क्रैब् कुर्वन्तु। अतः अहं सर्वेषां कृते धन्यवादं दत्त्वा अत्रैव विरमामि। धन्यवादः।